भगवते वासुदेवाय। अथाष्टमो अध्याय। अर्जुन उवाच। किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तमं अधिभूतं च किं प्रोक्तं अधिदेवं किमुच्यते अधियज्ञ कथं कोत्र देहेस्मिन् मधुसूदना प्रयाण काले च कथं गेयोऽसि नियतात्मभि। श्री भगवान उवाच। अक्षरं ब्रह्म परमं स्वभावाध्यात्मोच्यते भूतभावोद्भवकरो विसर्ग कर्म संगिता अधिभूतं क्षरो भावा पुरुषश्चाधिदेवतं अधियज्ञोऽहमेवात्र देहदेहभृतां मदा। अन्तकाले च मामेव स्मरान्मुक्त्वा कलेवरा यः प्रयाति शमद्भावं याति नास्त्यत्र संशया यं यं वापि स्मरन् भावम् तज्यत्यन्ते कलेवरं तं तमेवेति कौन्तेया सदा तद्भावभाविता। तस्मात् सर्वेषु कालेषु मामनुस्मरयुद्ध च मय्यर्पितमनो बुद्धिः मामेवेशस्य संशया। अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यम् याति पार्थानुचिन्तयन्। कविं पुराणम् अनुशासितारा अणोरणीयां समनो स्मरेद्या सर्वस्य धातारं अचिन्त्यरूपम् आदित्यवर्णं तमसा परस्ता। प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश सम्या सतं परं पुरुषमुपेति दिव्यम्। यदक्षरं वेदविदो वदन्ति विशान्त्यात् यतयो वितरागा यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षे
सर्वद्वाराणि संयम्या मनोरिद्धि निरुद्ध च मूर्ध्नाधायात्मना प्राणम् आस्थितो योगधारणाम् ॐ इत्येकाक्षरं ब्रह्मा व्याहरन् माम् अनुस्मरन् य प्रयाति त्यजन् देहम् स याति परमां गतिम् अनन्याचेता सततं यो मां स्मरति नित्यसा तस्याहं सुलभपार्था नित्ययुक्तस्य योगिना मामुपेत्य पुनर्जन्मा दुःखालयं अशाश्वतं नाप्नुवन्ति महात्माना संसिद्धिं परमां गता आ ब्रह्मभुवनालोका पुनरावर्तिनोर्जुन मामुपेत्य तु कौन्तेया पुनर्जन्मा न विद्यते सहस्रयुगपर्यन्तम् अर्यद्ब्रह्मणो विदु रात्रियुगसहस्रान्ता तेहोरात्रुविदो जना अव्यक्ताद्व्यक्तव्यसर्वा प्रभवन्त्यहरागमे रात्रागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामसेवायं भूत्वा भूत्वा प्रलीयते रात्रागमे वशपार्थ प्रभवन्त्यहरागमे परस्तस्मात् भावोऽन्यो व्यक्तो व्यक्त सनातना यस सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तो अक्षर इत्युक्तास् यमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तद्धामं परमं मम पुरुषास परपार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृतं चैव योगिना प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभा अग्निज्योतिरः शुक्ला षण्मासोत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्म ब्रह्मविदो जनः धूमो रात्रि तथा कृष्णा षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योति योगी प्राप्य निवर्तते शुक्ले कृष्णे गतीयेते जगत शाश्वते मते एकया यात्यनावृत्तिम् अन्यया
वर्तते पुनः। नैते श्रुति पार्थ जानान् योगी मुयति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुना। वेदेषु यज्ञेषु तपसु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपेति चाद्यम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमो अध्यायः।